ॐ श्री गणेशाय नमः। देवैः कृतां महाविष्णु स्तोत्रम्। सूत उवाच ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्विताम्। स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता। देवा ऊचुः जय विष्णो रमेशाद्या महापुरुषपूर्वजा। दैत्यारे कामजनका सर्वकामफलप्रदा। महावराह गोविन्दा महायज्ञस्वरूपका। महाविष्णो ध्रुवेशाद्या जगत् उत्पत्तिकारणा। मत्स्यावतारे वेदाना मुद्धाराधाररूपका। सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जया कूपार दैत्यारे सुरकार्यसमर्पका। अमृताप्तिकरेशाना कूर्मरूपाय ते नमः। जयाति दैत्यनाशार्था मादिसूकररूपधृक्। मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः। करजैर्वरदृक्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्यास्वरमोहितां बलिं छञ्छलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे। श्रीमद्दाशरथे तुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः भारक्रान्तां महीं योषा उञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः। तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः। दशावतारस्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु। रूपं येन त्वया देव कोऽन्यस्तत्तोदयानिधिः। इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ। भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं मत्तो देवा परमदुर्लभं। ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः। मयि भक्तिं परां कृत्वा न तं शोकः स्मृतेत् कदा। अलक्ष्मीः कालकर्णी च नाक्राम्येतगृहं सुरा। नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा
न रोगावातिकापैता श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्तति चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्तिमुक्तिः न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद्संशयम् नाशयामि न सन्देहश्चात्र कार्यो नरैव च एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुच्चुर्दृशा कपिः सूत उवाच ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णो ध्रुवेशाद्या जगत् उत्पत्तिकारणा मत्स्यावतारे वेदाना मुद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपार दैत्यारे सुरकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयातिदैत्यनाशार्था मादिसूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यास्वरमोहितां बलिं चञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रुविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः भारक्रान्तां महिं योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारस्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देवा कोऽन्यस्तत्तो दयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच
प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तो देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्मरेत् कदा अलक्ष्मीः कालकर्णी च नाक्राम्येतगृहं सुरा नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकापैता क्लेश्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्तति चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्धसाधकम् एतस्य पठनानृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद् नाशयामि न सन्देहश्चात्र कार्योर्नरेव च एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुच्चुर्वृषाकपि सूत उवाच ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णो ध्रुवेशाद्या जगत् उत्पत्तिकारणा मत्स्यावतारे वेदाना मुद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपारदैत्यारे सुरकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयातिदैत्यनाशार्था मादिसूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यास्वरमोहितां बलिं चञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्नाय ते नमः दुष्टराक्षसपौलश्च शिरच्छेदपटीयसे श्रीमद्दाशरथेतुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः भारक्रान्तां महिं योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः
दशावतारस्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देवा कोऽन्यस्तत्तो दयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तो देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्मरेत् कदा अलक्ष्मीः कालकर्णी च नाक्राम्येतगृहं सुरा नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकापैता क्लेश्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्तति चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुलोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्तिमुक्तिः न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद् नाशयामि न सन्देहश्चात्र कार्योर्नरेव च एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुच्चुर्वृषाकपि सूत उवाच ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णो ध्रुवेशाद्या जगत् उत्पत्तिकारणा मत्स्यावतारे वेदाना मुद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपारदैत्यारे सुरकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयातिदैत्यनाशार्था मादिसूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृक्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यास्वरमोहितां बलिं छञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलश्च शिरच्छेदपटीयसे श्रीमद्दासरथे तुभ्यं नमोऽनन्तक्रमाय च
कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः भारक्रान्तां महिं योषा उञ्जुहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसा निवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारस्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तोदयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तो देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्मरेत् कदा अलक्ष्मीः कालकर्णी च नाक्राम्येतगृहं सुरा नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकापैता क्लेश्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्तति चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनानृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद्संशयम् नाशयामि न सन्देहश्चात्र कार्योर्नरेव च एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुच्चुर्वृषा कपि सूत उवाच ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णो रमेशाद्या महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णो ध्रुवेशाद्या जगत् उत्पत्तिकारणा मत्स्यावतारे वेदाना मुद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपार दैत्यारे सुरकार समर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयाति दैत्यनाशार्था मादिसूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः
नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यास्वरमोहितां बलिं चञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः भारक्रान्तां महीं योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारस्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तोदयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तो देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्मरेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकापैता क्लेश्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्तति चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनानृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद्संशयं नाशयामि न सन्देहश्चात्र कार्योर्नरेव च एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुच्चुर्वृषा कपि सूत उवाच ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा
महावराह गोविंद महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगत उत्पत्ति कारणा मत्स्यावतारे वेदाना मुद्धाराधार रूपका सत्यव्रतधराधीशा मत्स्य रूपाय ते नमः जया कूपार दैत्यारी सुरकार समर्पका अमृताप्तिकरेशाना कूर्म रूपाय ते नमः जयाति दैत्यनाशार्था मादिसूकर रूपधृक् मह्युद्धार कृतोद्योगा कोल रूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यास्वरमोहितां बलिं चञ्चलयामाश तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दासरथे तुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः भारक्रान्तां महिं योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारस्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देवा कोऽन्यस्तत्तोदयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तो देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्मरेत् कदा अलक्ष्मीः कालकर्णी च नाक्राम्येतगृहं सुरा नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा न रोगावातिकापैता क्लेश्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्तति चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुलोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनानृणां भुक्तिमुक्तिन दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद् संशयं नाशयामि न सन्देहः
चात्र कार्योर्नरेव च। एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुच्चुर्वृषाकपि। सूत उवाच ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां। स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता। देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा। दैत्यारे कामजनका सर्वकामफलप्रदा। महावराह गोविन्दा महायज्ञस्वरूपका। महाविष्णो ध्रुवेशाद्या जगत् उत्पत्तिकारणा। मत्स्यावतारे वेदाना मुद्धाराधाररूपका। सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जया कूपारदैत्यारे सुरकार्यसमर्पका। अमृताप्तिकरेशाना कूर्मरूपाय ते नमः। जयातिदैत्यनाशार्था मादिसूकररूपधृक्। मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः। करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्यास्वरमोहितां बलिं चञ्चलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे। रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलश्च शिरच्छेदपटीयसे। श्रीमद्दाशरथे तुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः भारक्रान्तां महिं योषा उञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः। तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये। बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते। कल्किरूपं समादध्यो देवदेवाय ते नमः। दशावतारस्ते देवा भक्तानां रक्षणाय वै। दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु। रूपं येन त्वया देवा कोऽन्यस्तत्तोदयानिधिः। इत्येवं देवदेवेशां स्तुत्वा स्वीपीतवाससां। प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः। उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ। भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं मत्तो देवा परमदुर्लभं। ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः। मयि भक्तिं परां कृत्वा न तं शोकः स्मरेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा। नोपसर्गा न वेताला
नग्रहा ब्रह्मराक्षसा नरोगावातिकापैता क्लेश्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्तति चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्तिमुक्तिन दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तत्संशयम् नाशयामि न सन्देहश्चात्र कार्योर्नरेव च एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुच्चुर्वृषाकपि सूत उवाच ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णो ध्रुवेशाद्या जगत् उत्पत्तिकारणा मत्स्यावतारे वेदाना मुद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपारदैत्यारे सुरकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयातिदैत्यनाशार्था मादिसूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृक्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यास्वरमोहितां बलिं चञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथेतुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छनैः भारक्रान्तां महिं योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारस्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देवा कोऽन्यस्तत्तोदयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः
श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं गृणध्वं च वरं मत्तो देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्मरेत् कदा अलक्ष्मीः कालकर्णी च नाक्राम्येतगृहं सुरा नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा न रोगावातिकापैता क्लेश्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्तति चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुलोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद्संशयं नाशयामि न सन्देहश्चात्र कार्योर्नरेव च एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुच्चुर्वृषा कपि।